न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुति महो न चाह्वानं ध्यानं तदपि च न जाने स्तुति कथा न जाने मुद्रास्ते तदपि च न जाने बिलपनं परं जाने मातस्तदनुसरणं क्लेशहरणं विधेर्ज्ञानेन द्रविण विरहे नालसतया विधेया शक्यत्वा तव चरण योर्जा च्युतिरभूत् तदेतत् क्षन्तव्यं जननी सकलो धारिणी शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननी बहवः सन्ति सरला परं तेषां मध्ये विरलतरलोहं तव सुतः मदीयो यं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातरमातस्तव चरण सेवान रचिता नवादत्तं देवी द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरूपमं यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविध विधि सेवा कुलतया मया पञ्चाशीते रधिकमपनीते तु
बयसि इदानीं चेन्मातस्तव यदि कृपा नापि भविता निरालम्बो लम्बो दरज निरालम्बो लम्बोदर जननी खंजामि शरणं स्वपाको जलपाको भवति मधु पाकोपम गिरा निरातंको रंको विहरति चिरं कोटि कनकहि तवापर्णे कर्णे विशति मनु वर्णे फलमिदं जनः को जानीते जननी जप नियम जप विधौ चिताभस्म लेपो गरलमसलं दिक्पटधरो जटाधारी कंठे भुजगपति हारी पशुपति कपाली भूतेशो भजति जगदीशैकपदवी भवानी त्वत्पाणि ग्रहण परिपाटी फलमिदं न मोक्षस्याकाङ्क्षा भवविभव चापि च न मे न विज्ञानापेक्षा शशिमुख सुखे चापि न पुनः अतस्त्वं संजाचे जननी जननं जातु मम वै वीराणि रुद्राणि शिव शिव भवानीति जपतः नाराधिता सिविधनां विविधोपचारे किंरुक्षचिन्तनपरे न कृतं वचोभिः श्यामे त्वमेव यदि किञ्चिन्मज्जनाथे दस्ते कृपान् मुचितमं परं तवैव आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवे शिवे नेतच्छठत्वं मम भावेथा क्षुधात्रिखार्ता जननीं स्मरन्ति जगदम्बे एतत् मन्त्रविचित्रकिं परिपूर्णा करुणास्ति चेन्मयी अपराधपरम्परा प्रीतं नहि माता समुपेक्षते सुतं तस्मः पातकी नास्ति पापग्नि त्वत्समानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु।